ह्रीं भगतो चन्ति शुक्रास्ताः पश्यत्पुरुषो न भवन्तु शिवेन मा दक्षिणा पश्यला चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममामः तां महामह जातवेदो लक्ष्मीर्ममनुपगामिनीं यस्यां हिरण्यं विधेयं कामस्वं पुरुषानः ॐ जातवेदशेषनवामसो ममनाति यतो निदहानि पुरुषं जातमग्रतः तेन देवा अजतः तां महावः जातवेदो लक्ष्मीर्ममनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान्निर्देयं पुरुषाणम् यस्य पुरुषं जातमग्रतः तेन देवा अजतः तां महावः जातवेदो लक्ष्मीर्ममनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान्निर्देयं पुरुषाणम् यस्य